व्यवहारशास्त्रम्। दृढसङ्कल्पः त्रिविक्रमः पुनश्च वृक्षस्य समीपं गत्वा शवं स्कन्धे आरोप्य यथा पूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः, हे राजन्, मध्यरात्रे भयजनके श्मशाने विघ्नान् अपरिगणय्य निरन्तरं गच्छतः भवतः अविरतप्रयत्नस्य दर्शनेन भासते यत् भवान् न केवलं राजनीतिशास्त्रम् अपि तु अन्यानि सर्वाणि शास्त्राणि अपि अधीतवान् इति। सर्वाणि शास्त्राणि अधीतवान् अपि कश्चित् व्यवहारज्ञानरहितः भवति चेत् उपहासस्य विषयः भवति कदाचित्। पूर्वं विकासः विशाखः चेति उभौ शास्त्रज्ञौ स्वसमीपम् आगतवतां मार्गदर्शनं कुरुतः स्म। तयोः कः वस्तुतः शास्त्रज्ञः इति न ज्ञायते स्म। तयोः कथां वदामि, श्रद्धया शृणोतु तावत् इति उक्त्वा कथाम् आरब्धवान्। माधवपुरे विकासनामकः धनिकः आसीत्। पूर्वजैः सङ्गृहीता सम्पत्तिः एव अधिका आसीत् इति कारणेन सः किमपि कार्यम् अकुर्वन् सुखेन जीवनं यापयति स्म। स्वस्य अतृप्तिनिवारणार्थं सः शास्त्राभ्यासम् आरब्धवान्। किमपि न ज्ञायते चेत् सः ज्ञातवतां पण्डितानां समर्पकं कृत्वा सन्देहपरिहारं करोति स्म। एवं केषुचित् एव दिनेषु विकासः शास्त्रज्ञः अभवत्। तदारभ्य तस्य मनसि भासते स्म यत् मां परितः विद्यमानाः सर्वे मूढाः इति। तैः कृतेषु कार्येषु कोऽपि दोषः दृश्यते स्म तेन। यदि विकासः दोषं दर्शयति तर्हि ते कुपिताः भवन्ति स्म। दोषप्रदर्शनेन विना स्थातुं विकासस्य शास्त्रज्ञानयुतं मनः न अङ्गीकरोति स्म। विकासः धनिकः आसीत् इति कारणेन बहवः जनाः तस्य समीपं साहाय्यं मार्गदर्शनं च प्राप्तुम् आगच्छन्ति स्म। ततः धनलाभः अपि भवति इति ते जानन्ति स्म। एवं सति कदाचित् भीमनामकः कश्चित् तस्य समीपम् आगत्य, श्रीमन्, मम पुत्र्याः विवाहः निश्चितः अस्ति। 6 मासानाम् अनन्तरं विवाहः इति पूर्वं निश्चितम् आसीत्, किन्तु वरपक्षीयाः सप्ताहत्रयाभ्यन्तरे एव विवाहः भवेत् इति इदानीं वदन्तः सन्ति। विवाहार्थं 5,000 रूप्यकाणि आवश्यकानि। मम समीपे 2,000 रूप्यकाणि सन्ति। 6 मासेषु तावत् धनं सङ्गृहीतुं भविष्यति इति पूर्वं मम विश्वासः आसीत्, किन्तु अधुना किं करणीयम् इति न ज्ञायते इति उक्तवान्। विकासः अनुक्षणं तम् उक्तवान्, तत्र किमर्थं चिन्ता? 6 मासपर्यन्तम् उत्तमः मुहूर्तः नास्ति इति शास्त्रं वदति। एतं विषयं वरपक्षीयान् वदतु इति। श्रीमन्, अहं तं विषयं जानामि, किन्तु वरगृहे कश्चित् वृद्धः अस्ति। सः मरणात् पूर्वं प्रपौत्रं द्रष्टुम् इच्छति। यदि मुहूर्तः सम्यक् न स्यात् तर्हि अनन्तरं शान्तिं करिष्यामः इति वदन्तः सन्ति ते। अतः अधुना विवाहः करणीयः एव इति उक्तवान् भीमः। क्षणकालस्य मौनस्य अनन्तरं भीमः, वरः सुन्दरः, धनवान्, गुणवान् च अस्ति। एतादृशः वरः पुनः लभ्येत इति मम विश्वासः नास्ति। उत्तममुहूर्तात् अपि उत्तमसम्बन्धः एव प्रमुखः खलु। अतः अहम् अपि
तेषाम् अपेक्षानुगुणं विवाहः शीघ्रं करणीयः इति चिन्तयन् अस्मि। तदर्थं भवान् किञ्चित् धनसाहाय्यं करोति चेत् इति मन्दं वदन् आसीत्। तदा विकासः शास्त्रविरुद्धं पुत्र्याः विवाहं कर्तुम् इच्छति किम्? भवान् कीदृशः पिता भोः? अहं भवादृशस्य साहाय्यं निश्चयेन न करिष्यामि इति उक्तवान्। श्रीमन् किन्नरपुरस्य विशाखवर्यः अपि महान् पण्डितः अस्ति। शास्त्रेषु भवतः यावत् ज्ञानम् अस्ति ततोपि अधिकं ज्ञानम् अस्ति तस्य। पुत्र्याः सुखार्थं शास्त्रं धिक्कृतवतः मम धैर्यं सः अपि अभिनन्दितवान् अस्ति। अतः भवतः वचनं मयि आश्चर्यम् एव जनयति इति उक्त्वा कोपेन ततः निर्गतवान् भीमः। स्वसूचनां भीमः अन्यथा गृहीतवान् इति विकासस्य बहु खेदः अभवत्। तदा एव शशिकान्त नामकः कश्चित् तस्य समीपम् आगत्य उक्तवान्, अहं ग्रामात् बहिः विद्यमानम् एकं गृहं क्रेतव्यमिति निश्चितवान् अस्मि। तद् बहु सुन्दरं विशालं च अस्ति। मूल्यम् अपि न्यूनम् अस्ति, किन्तु गृहस्य पृष्ठतः बहु नारिकेलवृक्षाः सन्ति इति। नारिकेलवृक्षाः सन्ति चेत् उत्तमम् एव खलु, तेन धनम् अपि लभ्यते इति उक्तवान् विकासः। एतत् श्रुत्वा शशिकान्तः उक्तवान्, अस्माकं कुटुम्बस्य विषये नारिकेलवृक्षः अशुभकरः अस्ति। पूर्वम् अस्माकं वाटिकायां नारिकेलवृक्षस्य आरोपणसमये एव मम पितामहः दिवङ्गतः। पश्चात् मम पिता अपि रुग्णः अभवत्। तस्य वृक्षस्य उत्पाटनानन्तरम् एव पिता स्वस्थः अभवत्। अधुना अपि मम पिता किञ्चित् अस्वस्थः अस्ति। अतः तद् गृहं क्रेतुं मम भयं भवत् अस्ति इति। तदा विकासः हसन् उक्तवान्, अन्धविश्वासेन वृथा उत्तमात् अवकाशात् भवान् वञ्चितः मा भवतु। एकस्मिन् शुभे मुहूर्ते गृहं क्रीणातु। वाटिकायां विद्यमानैः नारिकेलवृक्षैः कदापि हानिः न भवति इति शास्त्रं वदति। भवतः पितुः आरोग्यार्थं नारिकेलम् उत्तमम् एव इति। शशिकान्तः तत् अनङ्गीकुर्वन् विकासम् उक्तवान्, श्रीमन् भवान् एव तद् गृहं क्रीणातु। पश्चात् तान् नारिकेलवृक्षान् कर्तयतु। अनन्तरम् अहं भवतः गृहं क्रेष्यामि। वृक्षान् कर्तयित्वा एव गृहं मह्यं ददातु इति अहं गृहस्वामिनम् उक्तवान्। किन्तु पुत्रवत् वर्धितान् तान् वृक्षान् सः स्वयं छेत्तुं न इच्छति इति। सः गृहस्वामी सम्यक् एव उक्तवान् अस्ति। फलदातारं कल्पवृक्षं कोऽपि कर्तयति वा? भवादृशस्य मूर्खस्य साहाय्यम् अहम् अपि न करोमि इति उक्तवान् विकासः। भवान् एव मां मूर्खः इति वदन् अस्ति। किन्नरपुरस्य विशाखः मम पितृभक्तिं बहुधा श्लाघितवान् अस्ति इति उक्त्वा शशिकान्तः ततः निर्गतवान्। एवमेव बहूनां मूर्खात् विकासः किन्नरपुरस्य विशाखस्य नाम श्रुतवान्। अतः विशाखस्य विषयः ज्ञातव्यः इति कुतूहलम् उत्पन्नं विकासस्य मनसि। सः स्वसमीपम् आगतवान् सर्वान् श्लाघते इति विचारम् अपि विकासः लक्षितवान् आसीत्। सर्वेपि तस्य शास्त्रज्ञानं प्रशंसन्ति स्म। अतः विशाखस्य शास्त्रज्ञानं कीदृशमिति ज्ञातव्यम् इति विकासः चिन्तितवान्। किन्नरपुरं प्रति गमनात् पूर्वं
स्वस्य शास्त्रज्ञानविषये जनानाम् अभिप्रायः कः अस्ति इत्यपि ज्ञातुम् इष्टवान् विकासः। तस्मिन् एव समये अनिरीक्षिततया कश्चित् सन्यासी तस्य गृहम् आगतः। आगतं सन्यासिनं योग्यरीत्या सत्कृत्य विकासः तं प्रार्थितवान्। स्वामिन्, अहं बहूनां शास्त्राणाम् अध्ययनं कृत्वा अधिकं ज्ञानं सम्पादितवान् अस्मि। मम शास्त्रज्ञानस्य स्तरः कीदृशः अस्ति इति भवता परीक्ष्य वक्तव्यम् इति। शास्त्रज्ञानेन बुद्धिमत्ता वर्धते, किन्तु ततः व्यवहारज्ञानं वर्धते इति न। शास्त्रज्ञानं तु अपारम्। तथापि किमर्थं भवान् स्वस्तरं ज्ञातुम् इच्छति इति पृष्टवान् सन्यासी। शास्त्रज्ञानम् अन्येभ्यः उपकारकं भवेत् इति मम इच्छा, किन्तु यस्मै कस्मै अपि तत् न रोचते तदर्थम् इति अहं न जानामि इति उक्तवान् विकासः। तस्य वचनं श्रुत्वा हसित्वा साधुः उक्तवान्, सर्वेषु शास्त्रेषु व्यवहारशास्त्रमेव मानवस्य विशेषोपकारकम् अस्ति। शास्त्राध्ययनेन स्वबुद्धिमत्तां वर्धयित्वा व्यवहारे तस्याः उपयोगः करणीयः। स्वसमीपं कोऽपि साहाय्यं याचित्वा आगच्छति चेत् तस्य उपदेशः न करणीयः, अपि तु यदि शक्यं साहाय्यं करणीयम्। नो चेत् मौनेन स्थातव्यम् इति व्यवहारशास्त्रं वदति इति। मूर्खाणां साहाय्यं शास्त्रज्ञैः न अङ्गीक्रियते, अतः तेषां विवेकवर्धनार्थम् अस्माभिः कर्तव्यबोधनात् ऋते किम् अन्यत् कर्तुं शक्यते इति पृष्टवान् विकासः। साहाय्यं कर्तुं न शक्यते चेत् श्लाघनेन साहाय्यार्थी तोषणीयः इति व्यवहारशास्त्रं वदति इति उक्तवान् सन्यासी। विकासः सन्यासिनं संशयेन पश्यन् उक्तवान्, मूर्खाणां तोषणार्थम् असत्यकथनं न युक्तं खलु। शास्त्रज्ञाः केऽपि एवं न कुर्वन्ति इति। सन्यासी तस्य वचनानि निराकृत्य शास्त्रसम्मतरीत्या मूर्खाणां श्लाघनं कथं करणीयम् इति यदि भवान् ज्ञातुम् इच्छति तर्हि किन्नरपुरं गत्वा विशाखस्य व्यवहारान् अवलोकताम्। सूक्ष्मतया अवलोकनेन भवता बहवः विषयाः ज्ञायन्ते इति उक्तवान्। सन्यासिनः मुखात् अपि विशाखस्य विषयं श्रुतवती विकासे विशाखस्य दर्शनेच्छा तीव्रा जाता। सः अनुक्षणमेव प्रस्थाय किन्नरपुरं गतवान्। किन्नरपुरे विद्यमानेषु गृहेषु अत्यन्तं विशालतमं गृहम् आसीत् विशाखस्य। यदा विकासः तत्र प्राप्तवान् तदा विशाखः स्वगृहे एकस्मिन् विशाले प्रकोष्ठे उपविष्टवान् आसीत्। सः प्रकोष्ठः पूर्णतया रत्नकम्बलेन आच्छादितः आसीत्। विशाखस्य मुखं ज्ञानदीप्त्या प्रकाशते स्म। तस्य पार्श्वे देवदत्तनामकः चतुर्दर्शीयः युवकः उपविष्टः आसीत्। तस्य दक्षिणहस्ते एकः वेणुः आसीत्। पार्श्वे उत्पीठिकायाम् एकं पुस्तकम् आसीत्। पुरतः एव एकं विशालं कृष्णफलकम् आसीत्। पार्श्वे लघुसुधाखण्डः आसीत्। विशाखस्य पुरतः किञ्चित् दूरे अनेके जनाः उपविष्टाः आसन्। तेषु किञ्चित् कविः विशाखं वदन् आसीत्, श्रीमन्, प्राकृतिकशक्तयः एव मानवस्य जीवनं नियन्त्रयन्ति। ताः अभयदायिकाः सन्ति। अतः अहं प्राकृतिकविषयान् अधिकृत्य एव कविताः रचितवान् अस्मि।
किन्तु अद्य पर्यन्तं मम कोऽपि लाभः न अभवत् तेन इति। अनुक्षणं विशाखः स्वपार्श्वे उपविष्टं देवदत्तं पश्यन्, भोः, भवतः पुस्तके किमपि उत्तमं पद्यम् अस्ति चेत् पठतु इति उक्तवान्। तदा देवदत्तः आत्मना रचितं किञ्चित् पद्यं पठितवान्, यच्च अर्थरहितं भावरहितं च आसीत्। किन्तु विशाखः तत् श्रुत्वा, आहो, कीदृशं सुन्दरं पद्यं रचितवान् अस्ति भवान्! निश्चयेन भवान् दैवांशसम्भूतः एव, अतः एव भवतः नाम देवदत्तः इति अस्ति इति देवदत्तस्य प्रशंसां कृतवान्। कविम् उद्दिश्य उक्तवान्, भोः कविवर्य, प्रकृतिमात्रे स्वकविताः समर्पितवतः भवतः दर्शनेन अद्य अहम् आत्मानं धन्यं मन्ये। वस्तुतः भवतः कवितायाः प्रयोजनस्य विषये सम्भाषणं कर्तुं मयि अर्हता एव नास्ति इति। कविः सन्तोषेण ततः निर्गतवान्। तदनु कश्चित् कृषकः विशाखम् उद्दिश्य, स्वामिन्, प्रतिवर्षं धान्यसमृद्ध्या मम गृहस्य कुसूलाः पूर्णाः भवन्ति, धान्यस्य मूल्यं वर्धताम् इति प्रतीक्षमाणेन मया कदापि धान्यं विक्रेतुं न शक्तम् एव। हानिं विना कदा वा अहं मम धान्यं विक्रेतुं शक्नोमि इति पृष्टवान्। तदा विशाखः देवदत्तम् उक्तवान्, वत्स, मम प्रेरणार्थम् एतस्य कृषकस्य चित्रं फलके लिखतु तावत् इति। देवदत्तः स्वेच्छया फलके अस्पष्टरेखाभिः किञ्चित् किमपि लिखितवान्। तच्चित्रं दृष्ट्वा विशाखः, आहो, अद्भुतम्! दृश्यमानं चित्रं सर्वे अपि रचयितुं शक्नुवन्ति। किन्तु भवता अस्य कृषकस्य मनसि विद्यमाना अस्तव्यवस्था बहु यथार्थतया रचिता अस्ति। तादृशं चित्रं रचयितुं भवता एव शक्यम् इति उक्त्वा क्षणं यावत् नेत्रे निमील्य पुनः उन्मील्य कृषकं पश्यन्, क्षामः यदि भवेत् तर्हि धान्यानां मूल्यं वर्धिष्यते। तदा यदि विदेशतः धान्यं निर्यातीक्रियते तर्हि अस्माकं देशस्य सुवर्णं सर्वं तत्र गच्छति। तथा न भवेत् इति मत्वा भवान् धान्यं सङ्गृहीतवान् अस्ति। सुवर्णं भवतः समीपे वा भवतु, राज्ञः समीपे वा भवतु, तत् अस्माकं देशे एव भवति खलु। भवादृशस्य महापुरुषस्य अभिनन्दनात् ऋते अन्यत् किं वा अहं कर्तुं शक्नोमि इति उक्तवान्। यदा सः कृषकः सन्तोषेण बहिः गतवान्, तदा काचित् महिला उत्थाय अग्रे आगतवती। सा विशाखम् एवं पृष्टवती, श्रीमन्, पुत्राणां सर्वे दोषाः क्षाम्यन्ते मया, किन्तु अन्ये केऽपि मम पुत्रेभ्यः प्रगताः भवन्ति चेत् तत् अहं सोढुं न शक्नोमि। सन्तोषेण भवितुं मया किं करणीयम् इति। विशाखः देवदत्तं वेणुं वादयतु इति उक्तवान्। यद्यपि देवदत्तः अपस्वरेण वेणुं वादयन् आसीत्, तथापि आहो, नादस्वरूपः परमेश्वरः अपि एवं वेणुं वादयितुं न शक्नोति। वेणुवादनं करतलामलकम् इव अस्ति भवतः इति तम् उक्त्वा तां महिलाम् उद्दिश्य, अम्ब, समग्रं विश्वम् एव स्त्रीशक्त्या पावनं जातम् अस्ति। स्वपुत्राः अन्येषां पुत्रेभ्यः प्रगताः भवेयुः इति इच्छाकारणं सर्वेषां मातॄणाम् अपि सहजमेव। किन्तु भवादृशः सत्यवादिन्यः लोके विरलाः। भवत्याः मातृहृदयाय सत्यगुणाय च नमो नमः।
नाहम् अधिकं वक्तुं प्रभवामि इति उक्तवान्। अग्रे श्रोतुम् अनिच्छन् विकासः स्वग्रामं प्रति प्रस्थितवान्। विशाखस्य समीपम् आगताः जनाः तस्मात् कीदृशं प्रयोजनं प्राप्नुवन्ति इत्येव न ज्ञातवान् विकासः। अतः तस्मिन् विषये सन्न्यासी एव प्रष्टव्यः इति निश्चितवान् सः। ग्रामस्य सीमायाम् एव विकासः सन्न्यासिनं दृष्टवान्। सः सन्तोषेण सन्न्यासिनः समीपं गत्वा आत्मना श्रुतं सर्वं न जानाति तस्मै निवेद्य, यतिवर्य, किमर्थं सर्वे विशाखं महापुरुषं भावयन्ति इति अहं न ज्ञातवान्। यस्मिन् कस्मिन् अपि शास्त्रे तस्य ज्ञानम् अस्ति इति न भासते मम। अध्येतव्यानां षण्णां शास्त्राणां नामानि अपि सः न जानाति उत न इति मम संशयः। कनिष्ठरूपेण तर्कस्य व्याकरणस्य च ज्ञानं भवेदेव शास्त्रज्ञस्य इति उक्तवान्। तदा सन्न्यासी उच्चैः हसन्, अहं तु मन्ये यत् सः न केवलं भवता उक्तानि शास्त्राणि अपि तु व्यवहारशास्त्रम् अपि जानाति इति। भवान् अपि गृहं गत्वा प्रथमं व्यवहारशास्त्रस्य अध्ययनं करोतु। आगामिवर्षे अस्मिन् एव समये अहं पुनः आगमिष्यामि। भवान् जनानां मार्गदर्शनं कथं करोति इति तदा द्रक्ष्यामि इति उक्त्वा अग्रे गतवान्। इत्थं कथां निरूप्य वेतालः, राजन्, विकासस्य अपेक्षया विशाखः एव परिपूर्णः शास्त्रज्ञानी इति मन्यते सन्न्यासी। किम् एतत् सः सम्यक् विमृश्य निर्णीतवान् अस्ति? आगतेभ्यः रोचताम् अथवा न रोचताम्, विकासः तु सर्वेभ्यः शास्त्रयुक्ताः सूचनाः एव यच्छति स्म। विशाखः तु देवदत्तनामकं कश्चित् मूर्खं द्वारीकृत्य प्रसङ्गानुसारं प्रयोजिकाः अप्रयोजिकाः च सूचनाः यच्छन् आगतान् सर्वान् श्लाघित्वा सन्तोष्य प्रेषयति स्म। तत् शास्त्रज्ञानम् इति कथं वा वक्तुं शक्यते? अध्येतव्येषु शास्त्रेषु व्यवहारशास्त्रनामकम् अपि किञ्चित् शास्त्रम् अस्ति किम्? अथवा उपहासार्थं सन्न्यासी विकासं तथा उक्तवान् किम्? मम प्रश्नानाम् उत्तरं जानन् अपि भवान् यदि न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भविष्यति इति उक्तवान्। तदा त्रिविक्रमः विकासस्य विशाखस्य च समीपम् आगच्छन्तः जनाः सामान्याः गृहस्थाः एव। शास्त्ररीत्या तेषां प्रश्नानाम् उत्तरदानं तु व्यर्थमेव। प्रसङ्गानुसारं तेषां प्रश्नानाम् उत्तरदानम् अथवा परिहारसूचनाम् एव वस्तुतः अपेक्षितम्। शास्त्रीयम् अपि अप्रियं हानिकारकं च मार्गदर्शनं कोऽपि व्यवहारकुशलः न करोति। विकासस्य ज्ञानं केवलं ग्रान्थिकम् आसीत्। आगतानां मनोधर्मं, तेषां वृत्तिषु उत्पद्यमानानां समस्यानां विषयं वा सः न जानाति स्म। अतः समस्यायाः मूलम् अजानन् किमपि एकम् उत्तरं ददाति स्म सः शास्त्रस्य नाम्नि। विशाखः तु तथा न आसीत्। आगतानां जनानां समस्याः अवगत्य तेषां मनसः क्षोभम् अजनयन् लौकिकरीत्या मूर्खं देवदत्तं माध्यमीकृत्य योग्यं तृप्तिकरं परिहारं सूचयति स्म सः। सन्न्यासिना सूचितं व्यवहारशास्त्रं ग्रन्थरूपेण न स्यात् नाम, परं सर्वेषां शास्त्राणां सारः एव व्यवहारशास्त्रं नाम।
तस्य एव अभावः विकासे अस्ति इति सन्न्यासी सम्यगेव अभिज्ञातवान् अस्ति। अतः विशाखः एव वस्तुतः शास्त्रज्ञानी इति निश्चितरूपेण वक्तुं शक्यते इति उक्तवान्। इत्थं वदता राज्ञा मौनस्य भङ्गः कृतः आसीत् इत्यतः शवान्तर्गतः वेतालः अनुक्षणम् एव शवेन सह अदृश्यः सन् पुनः वृक्षम् आरूढवान्।